कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्री गुरुभ्यो नमः। वन्दे संस्कृतमातरं। सर्वेभ्यः नमस्काराः। अद्य श्री रघुवीरगद्यस्य कवेः परिचयः। सः केवलं कविः न, तथापि अद्य कवित्वेन तस्य परिचयं कारयितुम् इच्छामि। अग्निपुराणे एका उक्तिः अस्ति, नरत्वं दुर्लभं लोके विद्या तत्र सुदुर्लभा शीलं च दुर्लभं तत्र विनयस्तत्र दुर्लभः इति। तत् अस्य अर्थमपि वक्तुम् इच्छामि। In this world, birth in the human race is by fortune अथवा अदृष्टवशात् मनुष्य जन्म प्राप्यते, and then to obtain knowledge and wisdom is harder. नरत्वम् एव दुर्लभं, तत् प्राप्य यदि विद्या अपि अस्माभिः प्राप्यते, विद्या प्राप्तुम् इतोपि दुर्लभता अस्ति. It's harder. It is still harder to have a noble character. शीलं च दुर्लभं तत्र, यतः एकैकः it is like greater than तथा स्तरः, उन्नतस्तरः. And the hardest to obtain with these three is humility. सर्वम् अस्ति, मानव जन्म अस्ति, विद्या अस्ति, सच्चारित्र्यम् अस्ति, तथापि विनयः न भवति. सर्वम् एकस्मिन् पुरुषे यदि द्रष्टुं शक्यते तत् अतीव दुर्लभ विषयः, तद् अतीव तद् विरलः. तादृश त्रयाणाम् अंशानां विद्या, शीलं तथा विनम्रता, एतेषां त्रयाणाम् अंशानां समन्वयं वयं श्री वेदान्तदेशिकेषु पश्यामः. कथमिति अद्य श्री वेदान्तदेशिक किञ्चित् जीवनचरित्रं पश्यामः. विनम्रता विषये वक्तुम् इच्छामि. आचार्याः पादुकासहस्रम् इति तेषां मेरुकृतिः. पादुकासहस्रम् इस् द मैग्नम् ओपस् आफ् श्री वेदान्तदेशिक. तत्र 32 पद्धतयः सन्ति. There are 32 chapters. Each chapter is called as a paddhati. तत्र एकं वैशिष्ट्यं तत्र वक्तुम् इच्छामि. पद्धतिः इति यत् पदम् अस्ति, पद्धतिः इत्युक्ते पदानां गतिः. तत्र पादुका देवी सा एव नायिका. पादुकासहस्रं तत्र 800 पद्यानां संग्रहः. मेरुकृतिः इति उक्तवती. It's a wonderful work of Sri Vedantadeshika. And there are 32 chapters. Each chapter is given a name Paddhati. Paddhati has also, it means style of walking. Tatra Prabhava Paddhatihi iti eka Paddhatihi asti. Tatra ekam padyam evam vadanti acharyaha. Nishesham ambaratalam yadi patrika syat saptarnavi यदि समेत्यमशी भवित्री वक्ता सहस्रवदनः पुरुषः स्वयं चेत् लिख्येत रंगपति पादुकयोः प्रभावः. तत्र आचार्याः एवं वदन्ति. अहं तु सामान्यः इति आचार्याः वदन्ति. मादृशानां का गतिः तत्र न जाने. तत्र वेदान्तदेशिकाः एवं वदन्ति. निःशेषम् अम्बरतलं यदि पत्रिका स्यात्. इदानीं रङ्गनाथस्य पादुकयोः वर्णनं कर्तुं ते इच्छन्ति. ते एवं
कथं रङ्गनाथस्य पादुकयोः वर्णनं करोमि, मम शक्तिः अस्ति वा इति तेषां मनसि अस्ति। रङ्गनाथस्य पादुकयोः कीदृशः प्रभावः इति वक्तुम् आचार्याः एवं वदन्ति। निःशेषम् अम्बरतलम्, अम्बरतलम् इत्युक्ते गगनं सम्पूर्णं निःशेषं, नाट् इवन् अ ट्रेस्, वितौट् एनी ट्रेस् बीइङ्ग् लेफ्ट्, निःशेषम् अम्बरतलं यदि पत्रिका स्यात्। इदानीम् अहं रङ्गपतेः पादुकयोः विषये लेखितुम् इच्छामि, तस्य प्रभावः कीदृशः इति। तत् कथमस्ति, पत्रम् आवश्यकं लेखितुं। किं पत्रं तत्? गगनमेव पत्रम्। अनन्तरं सप्तार्णवी यदि समेत्य मषी भवित्री, मषी इस् इङ्क्। सप्तार्णवी, सप्त समुद्राणां the depth and the vastness, even are the waters are compared to the ink, the sky is compared to the paper. अनन्तरं वक्ता कः? सहस्रवदनः पुरुषः स्वयं चेत्। आदिशेष तस्य सहस्रमुखैः यदि वक्तुं पारयति, लिख्येत रङ्गपतिपादुकयोः प्रभावः। मादृशः अत्र असमर्थः, तत्र गगनमेव पत्रं, सप्त समुद्राणां जलमेव, अथवा तत्र जलत्वम् अस्ति खलु, द फ्लूइडिटी, तद् मषी भवति। अनन्तरं वक्ता कः भवति? हू इस् द नरेटर्? आदिशेषः स्वयं यदि एवं, इफ् द कण्डीशन्स् आर् लैक् दिस्, लिख्येत रङ्गपतिपादुकयोः प्रभावः। तादृशः अस्ति श्रीरङ्गनाथस्य पादयोः प्रभावः इति तेषां तस्य नैत्यानुसन्धानम् इति। नैत्यानुसन्धानम् इत्युक्ते अहं कः तस्य विषये वक्तुं मम सामर्थ्यं नास्ति इति विनम्रभावः। सामान्यतः सर्वे महाकवयः, इदानीं रघुवंशेऽपि क्व सूर्यवंशप्रभो, यदा कालिदासः रघुवंशविषये वक्तुम् आरम्भं करोति, सः अपि चिन्तयति किं मम सामर्थ्यम् अस्ति वा रघुवंशराजानां विषये लेखितुम् इति। मनसि एतादृशी भावना यदा भवति, तदा तादृशमहाकवयः एवं स्वनम्रतां ते वदन्ति। आचार्याः नम्रता, अत्र विद्या अस्ति, सच्चारित्र्यम् अस्ति, विनयस्य विग्रहवान् आचार्यः। अस्तु, इदानीम् आचार्याणां जीवनविषये किञ्चित् वदामि। प्रत्येकस्य सृष्टि अस्मिन् जगति प्रत्येकस्य जीविनः जन्मनः कोऽपि उद्देशः अथवा किमपि कारणं भवति। अयोग्यः पुरुषः नास्ति इति तद्दिने उक्तवती। एकैकस्य जीविनः, तद् प्राणिः वा भवतु, सस्यं वा भवतु, मनुष्यस्य विषये किं वदामि, तद् अतीव दुर्लभजन्म। सामान्यानां विषये एव यदा एवम् अस्ति, महापुरुषाणां विषये तु इतोपि किमपि महत्कारणमेव स्यात्। गीताचार्यः वदति, यदा यदा हि धर्मस्य ग्लानिर्भवति भारत, अभ्युत्थानम् अधर्मस्य तदा आत्मानं सृजामि, तदात्मानं सृजाम्यहम्। अहम् आत्मानं भिन्न भिन्न प्रकारेण विविध अवतारेषु अहम् आत्मानं सृजामि इति वदति। किमर्थम् एतद् वदामि इत्युक्ते, यदा वेदान्तदेशिकानां जन्म अभवत्, तदा भारते का स्थितिः आसीत् इति किञ्चित् वक्तुम् इच्छामि। प्रायः तेषां कालः अत्रैव अस्ति। 860 शतकात् ते 100 वर्ष दीर्घायुः 101 years 960-1300 तेषां जीवितकालः। तेषां जन्मनः पूर्वं कथम् आसीत् भारते इति।
दक्षिणभारतस्य इतिहासे तत्र उत्तरभारते मुहम्मदीयानाम् आक्रमणं बहुधा भवति स्म। तेषाम् अत्रापि उपद्रवः दक्षिणभारते अपि आरब्धः। देहली सुल्तानः तदा अल्लाउद्दीन् सः आसीत्। तस्य सेनानी मल्लिकाफर् इति आसीत्। सः भारतम् आगत्य तत्र मठमन्दिराणां विशेषतया मन्दिराणां धार्मिकसंस्थायाः मन्दिराणां च विध्वंसकार्यं सः आरब्धवान्। बहूनि मन्दिराणि भग्नानि, श्रीरङ्गदेवालयस्य तु अत्यमूल्यवस्तूनि अपहृतानि। तत्र तस्मिन् स्थले धार्मिकसंस्थाः विध्वंसिताः। अनन्तरं बहु अतीव प्रक्षुब्धवातावरणम् आसीत्। तस्मिन् काले विद्यारण्ययतिः आसीत्, पिळ्ळै लोकाचार्यः इति, वेदान्तदेशिकः, एते सर्वे तेषाम् आक्रमणं बहुधा निरोद्धुं प्रयत्नं कृतवन्तः। एतत् अनन्तरं तत्पूर्वमपि एवमेव बहुधा आक्रमणकरी परिस्थितिः आसीत्। इदानीं किञ्चित् अन्यस्मिन् पार्श्वे पश्यामः। किञ्चित् एकत्र एवम् अस्ति स्थितिः। अनन्तसूरिः तोतराम्बा इति दम्पती तिरुपतौ तिरुमल वेङ्कटेशस्य दर्शनार्थं गतवन्तौ। ते अनपत्यतया पीडितौ। अनपत्यता इत्युक्ते they had no children. अनन्तरम् उभयोः स्वप्ने श्रीवेङ्कटेशस्य परमभक्तौ द्वावपि तस्मिन् दिने श्रीवेङ्कटेशस्य घण्टा, देवालये या घण्टा अस्ति तत् तोतराम्ब यदा सा तस्य मुखं प्रविष्टा, अनन्तसूरि महोदयः अपि तादृशमेव एकं स्वप्नं दृष्टवान्। अनन्तरदिने तत्र देवालये घण्टा अदृश्या जाता। अर्चकस्यापि स्वप्ने देवः श्रीनिवासः आगत्य तत्र कारणं किमपि अस्ति इति उक्तवान् इति कथा श्रूयते। तत् कथा वा भवतु, केवलं कपोलकल्पितकथा वा भवतु, किञ्चित् कालानन्तरं तोताराम्ब अनन्तसूरि दम्पत्योः एकः पुत्रः जातः। वेङ्कटेशवरप्रसादात् जातः इति कारणात् तस्य नाम वेङ्कटनाथः इति कृतम्। काञ्ची समीपे तूप्पुल् इति अग्रहारः, तत्र एव वेङ्कटनाथस्य जन्म अभवत्। घण्टा श्रीनिवासस्य घण्टा एव साक्षात् अवतार पुरुषरूपेण आगत्य एषः जातः इति सर्वे वदन्ति। यतः घण्टायाः कारणं घण्टायाः देवालये तत्र कारणद्वयं भवति। एकं तु अतीव मङ्गलकरनादः, अन्यत् यद् दुष्टशक्तयः सन्ति तेषां उच्चाटनं भवति। एवं घण्टावतारः इति एतस्याः नाम्नः सार्थक्यम् एते भजन्ते स्वकार्यैः। प्रशस्तयः वेदान्ताचार्यः अथवा वेदान्तदेशिकः, देशिकः इत्युक्ते आचार्यः इति, तत् साक्षात् रङ्गनाथेन दत्तम् इति, आचार्यमुखेन दत्तम् इति। अतः अनन्तरं यद्यपि स्तोत्रेषु अथवा कृतिषु वेङ्कटनाथ इति नाम दृश्यते, सः लोके वेदान्तदेशिकः, निगमान्तदेशिकः अथवा वेदान्ताचार्यः इत्येव प्रसिद्धः। अनन्तरं विद्वद्भिः दत्ता प्रशस्तिः कवितार्किककेसरी। कविः तर्के अपि सः कवित्वे तर्के केसरी, यथा मृगराजः अस्ति वने सः एव राजा, तत्र तादृशं कवित्वे तथा तर्के एषः एव राजसदृशः अस्ति इति। अनन्तरं रङ्गनायक्या, श्रीरङ्गस्य नायिकया सर्वतन्त्रस्वतन्त्रः इति
एवं प्रशस्तिः दत्ता इति। तत्र कृतीनां विषये पश्यामः। Probably there are more than 130 works composed by Sri Vedanta Deshika. तत्र सर्वं प्रधानतया अहं केवलं काव्यानां स्तोत्राणां विषये वक्तुम् इच्छामि। यादवाभ्युदयम् एतत्तु महाकाव्यं श्रीकृष्णस्य यथा रघुवंशकाव्यमस्ति तद् पुनः पुनः वक्तुम् इच्छामि। वेदान्तदेशिकाः महाकविना कालिदासेन अत्यन्तं प्रेरिताः। तत् सर्वत्र तेषां शैलीं यदा पश्यामः तदा ते बहु प्रभाविताः इति ज्ञायते। यादवाभ्युदयं यदुवंशजातस्य कृष्णस्य समग्र जीवनचरित्रमस्ति। तत्र अद्भुतं काव्यं हंससन्देशः इति रामायणस्य कथा। तत्र यथा तत्र मेघदूतकाव्यम् अस्ति, तत्र मेघः एव सन्देशं स्वीकृत्य गच्छति, यक्षस्य सन्देशं। तथा अत्र हंसः श्रीरामस्य सन्देशं स्वीकृत्य सीतां प्रापयति। कथा तत्रापि विविध स्थलानां वर्णनं, तत्र आन्ध्र तथा कर्णाटकयोः स्त्रियः, तत्र कृषिकस्त्रियः कथं ते व्यवहरन्ति, गीतं गायन्ति, क्षेत्रेषु कार्यकरणसमये तादृशविवरणानि सन्ति। तदपि एकम् अद्भुतं काव्यं हंससन्देशः इति। सुभाषितनीवि इति एतदपि 12 पद्धतयः सन्ति। तत्र 44,100 144 ब्यूटिफुल् सुभाषितास् आर् देर्। संकल्प सूर्योदयः इति नाटकम्। एतत्तु इट्स् एन् आलिगारिकल् प्ले इत्युक्ते तत्र पात्राणि नायकः सुमतिः इति all good characters are the minister, king, tatha, and all our vices, they are the villains there. Tadrisha natakam ekam paduka sahasram yatra Sri Ranganathasya padukayoho upari. Tatra the story goes that Sri Deshika was challenged by some other scholar कस्यापि नूतन विषयस्य वर्णनं कर्तुं तस्य समाह्वानं जातं। तदा देशिकाः सः अन्यः पण्डितः रङ्गनाथस्य किरीटविषये कृतवान् अथवा पादकमलयोः वर्णनं करोति। वेदान्तदेशिकाः रङ्गनाथपादुकयोः look at the beauty in this. अत्र प्रायः एतादृश कार्यम् अन्यः कोऽपि न कृतवान् इति मन्ये। We wonder, is it ever possible to compose 1008 verses just to describe Ranganatha's Paduka? Or even if you leave out some 8 or 10 shlokas, some introduction and other things, 1000 shlokas to describe Paduka. Is it ever possible? That lateral thinking in our ancestors, the great poets, we can see, and it's a marvelous work. Paduka Sahasram ekaika paddhatihi api अद्भुतम् आचार्याणां कवित्वस्य गणित ज्ञानस्य पादुका सहस्रम. There are so many wonderful things to tell about that. Even many mathematicians, especially the 30th paddhati, which is called as Chitrakavya paddhati, tatra chaturanga turaga bandha iti asti. In mathematics, this in chessboard, this knight's problem. Many scientists, they could not find the problem solution for this. And maybe in 18th century, Euler iti vadanti, Euler ityapi vadanti, saha etasya samadhanam uttaram praptavan iti. It's like this. There are 64 squares in a chessboard, and the knight
or the horse, it should travel each house only once. Tatha asti tasya, and to win that contest. And atra kim asti ityukte Ranganathasya padukayoh varnanam चतुरङ्गतुरगबन्धः तत्र अर्थः अपि अस्ति. एतादृश अस्माकं कल्पनातीतः विषयः एषः समग्रम् अस्ति अत्र. इट्स् अ कम्प्लीट्, इट्स् मैथमेटिक्स्, लाजिक्, कवित्व, भक्ति सर्वं मेलयित्वा एतादृश कृतिः आचार्यैः विरचितम् इति बहु अस्माकं गर्वः भवति. एतादृशः भारते अस्ति इति वक्तुम्. अनन्तरं महावीरवैभवं यद् वयं पश्यामः, रघुवीरगद्यम् इत्यपि प्रसिद्धम्. अत्र रामः नायकः, वीररसप्रधान रामायणस्य अत्र सौन्दर्यम् अनुभवामः. तत्त्वग्रन्थाः वेदान्तदेशिकैः बहवः एते श्रीरामानुजाचार्यस्य साक्षात् शिष्यः न, किन्तु रामानुज सिद्धान्त चतुस्सप्तति पीठाधिपतयः रामानुजाचार्यस्य, तत्र तस्यां परम्परायाम् आगतः एषः. तत्र अतः श्री विशिष्टाद्वैत सिद्धान्तस्य बहवः तत्त्वग्रन्थाः एतैः रचिताः, व्याख्यानग्रन्थाः, स्वतन्त्रप्रकरणग्रन्थाः, वादग्रन्थाः, शतदूषणी इति सिद्धान्तरहस्यग्रन्थाः, मणिप्रवाळशैली इत्युक्ते तमिळ् तथा संस्कृतभाषया यदा अथवा भाषाद्वयम् उपयुज्य यदा रचना भवति. मणिप्रवाळ, मणिः प्रवाळः, प्रवाळ इस् द पर्ल्, द्वयोः एतत् मेलनं भवति इति मणिप्रवाळशैली. शास्त्र सम्प्रदाय प्रक्रियाग्रन्थाः, तत्र रहस्यग्रन्थाः इत्यपि भवति. अष्टाक्षरमन्त्रस्य एवं भिन्नभिन्नद्वयमन्त्रस्य भिन्न तदेव एकः लोकः, प्रपञ्चः. देशिकप्रबन्धाः इति तमिळ् भाषया परशतं ग्रन्थाः रचिताः. अनन्तरं स्तोत्राणि, स्तोत्रकाव्यानि इति वक्तुम् इच्छामि. तानि केवलं स्तोत्राणि न, एकैकं स्तोत्रगुच्छमपि तत्र अत्यन्त रसभरितकवित्वम् अस्ति. उदाहरणार्थम् इदानीं हयग्रीवस्तोत्रं तदेव प्रथमं रचितवन्तः हयग्रीवस्य अनुग्रहेण इति. तत्र हयग्रीवं प्रार्थयन्ति, दिशन्तु मे देव सदा त्वदीया दया तरङ्गानुचराः कटाक्षाः, श्रोत्रेषु पुंसाम् अमृतं क्षरन्तीं सरस्वतीं संश्रितकामधेनुम्. मम सः वागीशः हयग्रीवः, अतः तं प्रार्थयन्ति आचार्याः, यद् मया उच्यते तत् श्रोत्रेषु अमृतं, यद् मम वाणी श्रोतारः ये सन्ति तेषां कर्णेषु कर्णरसायनं भवतु, तादृशं शक्तिं ददातु इति प्रार्थयन्ति. अनन्तरं जिह्वाग्रसिंहासनम् अभ्युपेयाः. हयग्रीव देवं ते प्रार्थयन्ति, कुत्र भवतः स्थानं? मम जिह्वायाः अग्रभागे, जिह्वाग्र अत्र सिंहासनम् अहं कल्पयामि, जिह्वाग्र सिंहासनम् अभ्युपेयाः. हे हयग्रीव, अत्र आगच्छतु, मम जिह्वाग्रे भवतां स्थानं भवतु इत्युक्ते जिह्वाग्रे लक्ष्मीर्वसति जिह्वाग्रे इति एकः श्लोकः अस्ति. इत्युक्ते अस्माकं वाक् कथं भवेत्? हयग्रीवस्य अनुग्रहेण गंगा प्रवाहवत् वाणी निस्सरेत्, तद् अर्थपूर्णमपि भवेत्, श्रोतॄणां कर्णयोः अमृतसमानं भवेत् इति तेषां प्रार्थना अस्ति. हयग्रीवस्तोत्रं तथा अस्ति. अनन्तरं तत्र अहं कानिचन उदाहरणानि वक्तुम् इच्छामि. अत्र स्तोत्राणां विषये, यतः
ते कवयः ते स्वयं कुत्रचित् सङ्कल्पसूर्योदय नाटके एवं वदन्ति, काव्येषु कोमलधियो वयमेव नान्ये। कस्मिंश्चित् वादप्रसङ्गे एवं वदति, काव्येषु कोमलधियः वयमेव न अन्ये, तर्केषु कर्कशधियो वयमेव नान्ये। तर्कसमये वादविवाद सिद्धान्त स्थापनसमये अत्यन्त कर्कशतर्केण तर्कम् असि यदा लैक् अ सर्ड् इट्स् यूस्ड्, तर्केषु कर्कशधियः वयमेव नान्ये, तन्त्रेषु निश्चितधियः, तन्त्रं नाम यत् सिद्धान्तस्य तत्त्वं यद्भवति तत्र निश्चितधियः, अस्माकं मनसि किञ्चिदपि संशयलेशः अपि नास्ति, तादृशाः वयं कृष्णे निवेशितधियो वयमेव नान्ये। भक्ति यदा भक्तिविषये पश्यामः, अस्माकं मनः सम्पूर्णतया भगवत्पादारविन्दयोः समर्पितः इति ते स्वयं कथयन्ति। इत्युक्ते तेषां इदानीं राजशेखरः इति कविः सः वदति, काव्यं कीदृशं भवति, शास्त्रकाव्यं, शास्त्राणि बहु कठिनानि भवन्ति, तत्र विषयः सामान्यानाम् अवगाहनार्थं किञ्चित् कष्टं भवति, अतः काव्यत्वेन कान्तासंहिता इत्येव लौकिककाव्यस्य अन्यनाम। तद्दिने उक्तवती प्रभुसंहिता वेदाः, मित्रसंहिता इतिहासपुराणानि, ततोपि अस्माकम् अतीव रुचिः यत्र भवति कान्तासंहिता। कान्ता इत्युक्ते का? बिलवेड्, यत् यां वयम् अत्यन्त प्रीत्या पश्यामः। इट् केन् बी द अदर् वे आल्सो, for a husband wife and for a wife it can be husband. यदा प्रीत्या उच्यते तस्य परिणामः भिन्नः एव भवति। इदानीं वैद्याः औषधं यच्छन्ति, तद् बहु तिक्तं भवति, वेरी वेरी बिट्टर् मेडिसिन्। तत् अतः किं कुर्वन्ति, तस्य उपरि एका देर् इस् अ sugar coated, the bitter pill will be coated with a sugar lining. तथैव काव्यस्य तादृशी शक्तिः अस्ति, अत्र नीतिः अपि अस्ति, वेदस्य सारः अपि अस्ति, यत् अस्माकं कर्तव्यं तत् अतीव रोचकतया, अतीव अस्माकं मनसि किञ्चिदपि भीतिः न भवति, अथवा एवं करणीयम् इति तत् कष्टमपि न भवति, तादृशं काव्यं तादृशं मार्गं दर्शयति। अतः कान्तासंहिततया उपदेशं करोति काव्यम्। अत्र आचार्याणां कवित्वस्य कानिचन उदाहरणानि वक्तुम् इच्छामि। अत्र पश्यतु, एतत् श्रीस्तुतिः इति महालक्ष्म्याः स्तुतिः। तत्र 25 स्तोत्राणि सन्ति अस्मिन् श्रीस्तुतिः इति स्तोत्रगुच्छे। अत्र ततः अष्टमश्लोकम् अत्र स्वीकृतवती। अस्य अर्थं वदामि। पश्यन्तीषु श्रुतिषु परितः सूरिवृन्देन सार्धं, मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदं, विश्वाधीशप्रणयिनि सदा विभ्रमद्यूतवृत्तौ, ब्रह्मेशाद्याः ददति युवयोरक्षसारप्रचारम्। मन्दाक्रान्तावृत्ते आचार्याणां कस्मिन् विषये वदामि, छन्दसां विषये वदामि वा, पदानां विषये पदचयनं वदामि वा, अथवा संस्कृतं, ये संस्कृतं पठितुम् इच्छन्ति तदा नूतनक्रियापदानां सङ्ग्रहः भवति, तत्र नूतनक्रियापदानां परिचयः भवति। एवमेव इट्स् अ कम्प्लीट् पैकेज्। तत् यदा बृहत् गजस्य लघुदर्पणे तस्य चित्रणं दर्शयितुं शक्यते वा, तादृशः आचार्यः। ही इस् अ कम्प्लीट् यूनिवर्सिटी इन् हिम्सेल्फ्। अस्तु, अत्र पश्यामः किम् अस्ति अत्र वैशिष्ट्यम् इति। पश्यन्तीषु श्रुतिषु परितः सूरिवृन्देन सार्धं, मध्ये त्रिगुणफलकं कृत्य, मध्ये कृत्य तद् एकपदं, मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदं, विश्वाधीशप्रणयिनि सदा बिभ्रमद्यूतवृत्तौ,
ब्रह्मेशाद्याः दधति युवयोः अक्षसारप्रचारम्. It's a beautiful प्रथमम् आङ्ग्लभाषया एतस्य अर्थं वदामि, अनन्तरं प्रत्येकस्य पदस्य. In this verse, it has been established that both Lord and Lakshmi are involved in the creation of the universe. Tadeva tesham karyam. And that has been explained with an example of a game of dice. It can be, you can take it as chess, or it can be Aksha Krida iti vadamah, Kannada bhashaya Pagade iti vadamah. Tad sa krida api bhavitum shakyate. Akshashara pracharam iti asti antima pade. Tad they are engaged in a game of dice, and this game is witnessed by the Nitya Suris and the Vedas. They are all standing and watching. The match is going on between the Lord and the goddess Mahalakshmi. So Vishwaksena, Garuda, Ananta, these are all standing and watching. Even Veda Purushaha Pitatra Santi. Madhye Kritya Triguna Phalakam, Trigunas. The sattva, raja, rajo gunaha, tamo gunaha eva phalakam. Tatra we need a board to play that, and that is the board made out of this trigunas. Vishwadhisha pranayini. Tatra tasyaha sambodhanam. Vishwadhishaha yaha asti Ranganathaha tasya pranayini. Srimannarayanasya pranayini Daita Patni Vallabha. Tatha anantaram we need pawns. Brahmeshadyaha akshashara pracharam dadati. They are the pawns. Brahma and all his creation, they are the pawns here. Shrutishu paritaha pashyantishu shrutishu paritaha. Suri brindena sardam. Ete akshashara pracharam Dyuta Vrittau. Dyuta Vritti is the game of dice. Vibhrama Dyuta Vrittau. They are, it's a Leela. The whole universe is a Leela, sport of their mind. Whatever they want, they wish they are, they can do it. Atra dvavapi kridataha. Tatra trigunameva phalakam. Anantaram Suri Brindaha. Tatra paritaha. Stitva te kridam pashyanti. Nirmita sthana vedam ityukte according to their ranks. Like if it is a chess board, we know the rook, the queen, the camel, all these they have allotted places, and the soldiers according to their ranks they are placed on the chess board. Anantaram tatha brahmeshadyaha akshashara pracharam dadati. Yuvayoho vibhramadyuta vrittau. Where does it happen? Both of you are playing this game of chess, and in this is the arrangement. Tatra etat kevalam stotra iti na vadami. Veda kale api, Veda mantreshu api asmakam rishayaha ativa रसिकाः इत्युक्ते तत्र रसो वै सः भगवान् रसस्वरूपी सः. अतः even the imagination of the sun, the chariot and the 7 days, everything with metaphors, our Vedic rishis, it's not dry. Indian Vedic tradition, why it fascinates even a foreigner or everybody is attracted towards this is there is nothing dry. Sarvatra Saundaryam asti. They compare the sun as he is driving the chariot with 7 horses. Sandhya, Usha, Tatra Chaya, Tasya Patni, Tatha, everything, whether it is Agni, Varuna, Sarvesham, there is a connection with nature, with beauty, everything. Idanim Venkatesha Suprabhatam Pashyantu Tatra सुप्रभात समये परितः अस्मान् परितः कथम् अस्ति पक्षिणः कूजन्ति
सुगन्धः अस्ति, विविधवृक्षैः सुगन्धः वाति, एवं तादृशमस्ति। सुप्रभातं जातम् उत्तिष्ठ इति तत् भगवन्तस्य उद्बोधनं भवति। सर्वत्र यत्किमपि शङ्करभगवत्पादानां स्तोत्रं स्वीकुर्वन्तु, सर्वत्र सौन्दर्यं काव्यत्वम् अस्त्येव, तत्र भक्तिः अपि अस्ति। सः किं करोति, कदाचित् भक्तः आत्मानं सः नायिकां मत्वा, भगवन्तं नायकं मत्वा, तयोः मध्ये अतीव सहज प्रेम भवति, तादृशम् अस्ति। कदाचित् वात्सल्येन करोति, कदाचित् भीत्या किमपि स्तोत्रं करोति, कदाचित् अधिकारवाण्या किमपि पृच्छति देवं। स्तोत्रेषु विविध नवरसान् अपि पश्यामः. So this is the first one, and let us go to this 33rd verse of Daya Shataka. This is a beautiful court scene. We can see the knowledge of logic of Acharya in this verse. Phala vitarana daksham pakshapatanabhigyam pragunam anuvidheyam prapya padma sahayam महति गुण समाजे मानपूर्वं दयेत्वं प्रतिवदसि यथार्हं पाप्मनां मामकानाम्. अत्र the three qualities a judge, one who gives a judgment, he should possess, is very, in a very subtle way it is indicated here. अत्र कः तादृशः निर्णायकस्थाने कः अस्ति, तत्र श्रीनिवासः अस्ति। स एव तत्र न्यायनिर्णयस्य सः सभाध्यक्षः। अनन्तरं तस्य साहाय्यं कर्तुं पद्मावती अस्ति, देवी पद्मावती अस्ति। Just imagine, visualize a court scene where the Jivatma, who is called as Aparadha Chakravarti. Kati aparadhan vayam kurmaha agonitam tad prati kshanam vayam aparadam kurvantaha eva bhavamaha, tadrashaha aparadi sthane asti. Anantaram sabhadyakshaha Srinivasaha Padmasahayaha ityukte Padmavatya saha upavishtavan asinaha asti. Guna Samajaha, it has jury also. Sarve Jnana, Shakti, Vairagya, Vatsalya, Madhurya, all these virtues, they are in that assembly. And there is only one lady, Padmavati, on the bench. And in that Guna Samaje, Pashyatu Tatra Padasya Chamatkaraha, Gunaha iti Pullinga Shabdaha. Guna Samaje, it's a male-dominated assembly. सर्वे उपविष्टाः, सर्वे न्यायनिर्णयं दातुं, सर्वे न्यायनिर्णयार्थं कुतूहलेन उपविष्टाः. निर्णायकः तु श्रीनिवासः एव. अनन्तरम् अस्मिन् सन्दर्भे अस्यां सभायां का आगच्छति, दयादेवी. She is also a queen. Acharya calls her as Daya Devi, Paduka Devi. These are the two new heroines created by Vedanta Deshika. And that Daya, that quality, all our scriptures, they talk a lot about Daya. Daya illada dharma yavudaya, Daya, Kabir, even in other bhajans we see, if a person doesn't have Daya, he is not fit to be called as a human being. Tatra that ardrata, humane qualities should be there iti. Tadrisha sabham Daya Devi pravishati like a defense lawyer. Sa kim karoti? Yeshah asti kalo aparadha chakravarti yaha aneka papa karyani kritavan. Tasya parataya sa vadam tatra karoti anantaram jayam api prapnoti. किंचिदत्र वक्तुम् इच्छामि कीदृशः सः अध्यक्षः कीदृशः इति. क्वालिटीस् आफ् ए जड्ज् ऐ वास् टेलिंग. फलवितरण दक्षम्. अत्र the three qualities of a judge, that uprightness,
upright. That's capacity to sift the right from the wrong and to pass the proper judgment. Tatra yaha yat karoti tadanugunam. Tatra arthadvayam shleshaha bhavati. Shlesha is the alankara which gives more than one meaning. एकं तु फलवितरणदक्षं यदा सामान्य न्यायनिर्णायकस्य विषये भवति अकार्डिंग टू हिज डीड्स. अत्र यत् भवति तस्य कर्म कर्मफलानुगुणं सः फलं फलवितरणं कर्तुं सः दक्षः is very capable. He will not give less, not more, according to whatever he deserves, he gives. अत्रापि निर्णायकस्य विषये अपि तथैव. पक्षपात अनभिज्ञं. पक्षपात is partiality. पक्षपात अनभिज्ञं. Anabhigyam ityukte impartiality. That means ignorance of partiality. Very he is very clever and he is not partial. Anantaram pragunam anuvidheyam. Atra dvidha artham vadanti panditaha. Praguna manuvidheyam. Manusmriti is a law that is followed, the constitution. Praguna manuvidheyam. Very obediently he follows the doctrines and laws. Ekahartha. Athava pragunam anuvidheyam. Praguna is prakrishta gunaha. He is full of all good qualities and accordingly he gives the judgment. And padmasahayam prapya. Of course, nothing happens with his decision alone. In every of his actions, Shri should be there. She is the consort. Without her, he cannot do anything. Even the same theme we can see even in this Shivananda Lahari and all that. Pranantum stotum Shiva-shaktya yukto yadi bhavati shaktaha prabhavitum nachedevam devo nakhalu kushala spanditum api. Without her, not even a small vibration or one that spandana is that not even, it cannot move even a bit on its own like that. Tatra api asti. Shiva-shaktyoho tatra Vagarthaviva sampruktav, that inseparable, that tadrisham vishayam tatra vadati, tathaiva atrapi padma sahayah evam asti saha mahati guna samaje. And the assembly, tatra bahu janaha santi, all these are sitting, and Daye, he is addressing the goddess, Daya Devi, she who has been personified here. Daye, tvam Katham agachati mamakanaam papmanam tvam manapurvam yatharham prativadasi. What does she do? Papmanam mamakanam. So many, we are all, we have done, we are the, we are standing in that that place where we have done that crime. It's a criminal court. Tadrasha sthale Yesha agachati, Dayadevi agachati, manapurvam yatharham prativadasi. Prativadaha ityukte, like defends. She defends. She she enters the court and she is the defense lawyer and she argues in such a way, manapurvam, without any, it's not a baseless argument. Yatharham manapurvam, pramana purvakam sa tatra vadam agre sthapayati, the points, everything. Tatra tadrishi asti daye iti vadati. Here, if you have read this Merchant of Venice, the lady Portia, she enters that court while giving the judgment. Tatha atrapi Daya Devi agatya तत्र कथं प्रमाणपूर्वकं न्यायं दापयति इत्युक्ते the essence is even एकः अपराधसहस्रं यद्यपि कृतवान् यदि शरणागतः भवति अहं किमपि न जानामि त्वमेव अनाथरक्षकः अन्यथा शरणं नास्ति इति यदा तत् सर्वस्वं यदा भगवती समर्पयति
तदा एषा किं करोति एवं करोति इति तत्र शरणागतितत्त्वस्य विशिष्टाद्वैतसिद्धान्ते अतीव मुख्यं स्थानमस्ति। अतः स्तोत्रेषु अपि सिद्धान्तविषयाः अपि भवन्ति, काव्यत्वमपि अस्ति, भाषायाः विविधप्रयोगाः अपि सन्ति। सर्वेषां मेलनं वेदान्तदेशिकस्तोत्रेषु तादृशविषयाः सन्ति. So just it's like sthali pulaka nyayena. Sthali pulaka nyaya means in a vessel, pulaka is the rice grain. यदि भवन्तः ज्ञातुम् इच्छन्ति, पूर्वं प्रेशर् कुकर् सर्वं नासीत्, पात्रे एव अन्नस्य पचनकार्यं भवति स्म। एकं धान्यं स्वीकृत्य तद् एवं कृत्वा तत् पक्वम् अस्ति वा इति पश्यन्ति। स्थाली पुलाक न्याय इत्युक्ते न्यायास् आर् द axioms, so they have a wider meaning and they are used like तद्दिने सिंहावलोकनम् इति उक्तवती. Before going to hunt, the lion will have a view of the forest. तथा भिन्न भिन्न काकतालीय न्यायः इति अस्ति। अत्र स्थाली पुलाक न्यायः, just if you test one grain, you need not test each and every grain. One grain if you test, then you will know whether it is cooked or not. तथा स्थाली पुलाक न्यायेन अहम् आचार्याणां कविता कौशलं दर्शयितुम् इच्छामि. And the third one is from Dehalisha Stotra. Dehali is the threshold, neither inside nor outside. Tadrisha yatra Hiranyakashipoho vadha jata narasimhena. That Dehali. A small, even like veranda thing, that outside the place is also called as Dehali. Dehalisha Stotra. There is a story behind that Dehalisha Stuti, the three Alvars and all that. Aham tat sarvam atra tat bahu dirgha bhavati. Kevalam atratya vaishishyam vaktum ichchami. Tatra bhakta priyatvai tatha parivardhamane mukta vihara vitatistava purvamasit haravalih paramatho rashana kalapaha तारागणस्तदनु मौक्तिक नूपुरश्रीहि. अत्र वामनः इति बलि चक्रवर्तेः समीपं पादत्रयं यः याचते तस्य त्रिविक्रमरूपस्य वर्णनम् अस्ति. भक्तप्रिया संबोधनम्. हे भक्तप्रिया, त्वयि तथा परिवर्धमाने. त्वयि तत्र त्वयि परिवर्धमाने सति सप्तमी प्रयोगः. As you were growing like the parivardhamane, paritah, you just covered all the worlds, tatha parivardhamane. So what are the changes that happened? Acharyaha ativa ramaniyataya varnayanti. Tatra kim asit taraganaha, that is the first word. Yatra asmin varnane taraganaha, there were stars. Stars usually they are in the sky. Kim asit taraganaha prathamam mukta vihara vitatihi tava purvam asit. So you started growing and the stars, the vast sky had many thousands of stars. That was like a canopy. Just imagine, close your eyes and imagine this scene. So the Lord is growing and the stars, they are like usually for special occasions, the king has a umbrella, or even for brides, they have this, that like that for veil or something decorated, this thing they cover and they hold it and bring her. Like that, it's like a canopy and all the stars are above the Lord. Mukta vihara vitatihi. Vitati is the canopy. Like we say chappara. Tatha asit. Anantaram purvam asit. Atha param haravalihi. And then later what happened? The Lord started growing. He crossed that also. Then all the stars
became Haravalihi. They became the necklace for the Lord. Haravalihi Param. Athaha, and then further he grew, he started growing. Rashana Kalapaha. Rashana is the kamarband, the band, the girdle that is wore. Tatra Rashana, Mekhala ityapi uchyate. Tat kim abhavat? Bhagavataha Rashana Kalapaha. It came to its waist and it became the girdle or Mekhana. Further as he grew, Tadanu Mauktika Nupura Shrihi. Nupura, then further as he grew, Mauktika Prathamam Mukta, and they are compared to the pearls. So Mauktika Nupura Shrihi. Then it became the anklet. Nupura Shrihi. Such a beautiful pearl studded anklet it became. Such a beautiful description, isn't it? Don't you feel when you recite this verse, when you are reciting the stotras, as you visualize these things, tatra eka karanam tu bhaktihi. Stotram bhaktya vadamaha, bhagavatah stutim kurmaha. तेन सह यदा अर्थस्य अवगमनम् अर्थ रसास्वादः अपि भवति, you cannot describe that experience. It will take you to some other world. तथा मनसि यदा स्तोत्राणि उच्यन्ते अर्थानुसन्धानेन तस्य परिणामः इतोपि द्विगुणितः, त्रिगुणितः अथवा दशगुणितः यत्किमपि तथा भवति. तादृशमेव अन्यमेकं पद्यमत्र वक्तुम् इच्छामि. गोपालविंशतेः पञ्चमः श्लोकः. This is a beautiful description of Krishna stealing butter. सर्वे जानीमः कृष्णः नवनीतचोरः इति. तस्य चित्रणं पश्यन्तु. तेषु दिनेषु दूरदर्शनं नासीत्, किन्तु श्रव्यकाव्यद्वारा एव जनाः रामायणं, महाभारतं, भागवतादिकं तेषां गृहे तत् पारायणं भवति स्म. चैत्रनवरात्रि, शरन्नवरात्रिषु यदा गृहे उत्सवः भवति तदा एतादृश धार्मिकग्रन्थानां कोऽपि उपन्यासकारः तस्य अर्थसहितं सः विवरणं वदति स्म. तदा जनानां मनसि ते रामायणस्य कथा इत्युक्ते साक्षात् त्रेतायुगमेव गच्छन्ति. तादृश शक्तिः अस्ति एतादृश काव्येषु. एतदपि नवनीतचोरस्य कृष्णस्य चित्रणम्. हर्तुं कुम्भे विनिहितकरस्वादुहय्यङ्गवीनम्. अत्र दोषः अस्ति, क्षम्यताम्. तत्र टङ्कनसमये ङ तत्र कवर्गस्य अन्तिमाक्षरं करणीयमासीत्. मम अज्ञानात् एतत् नास्ति, अतः क्षमां याचे. हर्तुं कुम्भे विनिहितकरस्वादुहय्यङ्गवीनम् दृष्ट्वा दामग्रहणचटुलां मातरं जातरोषां पायादीशत् प्रचलितपदो नापगच्छन्न तिष्ठन् मिथ्यागोपः सपदि नयने मीलयन् विश्वगोप्ता. कः सः कृष्णः? विश्वगोप्ता. गोप्ता इत्युक्ते रक्षकः. अनन्तरं मिथ्यागोपः. पश्यतु अत्र पदचमत्कारं गोप्ता, गोप इति अस्ति. गोपनम् इत्युक्ते रक्षणं. गोपः मिथ्यागोपः. सः गोपवेषधारी. तत्र आभीरपल्ली अमांग द कौहर्ड्स् तस्य वर्धनं जातं. तादृशस्थले अस्ति, गोपः अस्ति, किन्तु विश्वगोप्ता सः समस्तविश्वस्य रक्षकः. तस्य अन्तिमपदे एवम् अस्ति. किं कृतवान् अस्ति? स्वादु हय्यङ्गवीनं हर्तुं कुम्भे विनिहितकरः. स्वादु, very very butter, of course it's very delicious for him. Hayyangavinam. Hayyangavina is freshly got butter. Hayyangavina is a word used for that butter, which is very fresh butter, not stale. Swadu Hayyangavinam hartum, to take. Kumbhe vinihitakaраha. He has put his hand in the pot.
विनिहितकरः। अनन्तरं किं जातं? तदा माता यशोदा आगच्छति। कथम् आगच्छति सः? दामग्रहणचटुलां जातरोषां मातरं दृष्ट्वा, कीदृशी अस्ति माता? तस्याः हस्ते दाम इस् द रोप्. दामग्रहण, she has taken the rope from somewhere. चटुलाम् अतीव सम्भ्रमेण जातरोषां, तस्याः सा कुपिता अस्ति, सर्वदा एषः नवनीतं चोरयति इति कुपिता माता एवम् आगच्छन्ती अस्ति। जातरोषा सा आगच्छन्ती अस्ति। तां दृष्ट्वा ईषत् प्रचलितपदो, अत्र तृतीयपादे अस्ति, पायात् इति क्रियापदम् अन्ते भवति। पायात् ईषत् प्रचलितपदो। ईषत् इत्युक्ते किञ्चित्, ईषत् प्रचलितपदो। सः किं कृतवान्? हस्तः घटे, तत्र कुम्भे अस्ति। अनन्तरं माता कथम् अस्ति? जातरोषा अस्ति। एषः मातरं दृष्ट्वा किञ्चित् भीतः, धावितुम् इच्छति। पदम् अथवा पदः, तस्य पादः किञ्चित् चलितः। अनन्तरं किं करोति? खादितुम् इच्छा अस्ति। न अपगच्छन् न तिष्ठन्। किं कर्तुम् इच्छति सः? धावितुम् इच्छति, किन्तु न धावति। पश्यामः, समीपम् आगच्छतु माता, अनन्तरं किमपि कुर्मः, उपायम् इति भावः मनसि। एकः पादः किञ्चित् आकुञ्चितं, तत्र इट्स् स्लैट्लि बेण्ट्, द hand is in the part, one leg is like stretched and he is ready to run anytime. तादृश भङ्गिः तस्य। न अपगच्छन् न तिष्ठन्। सपदि नयने मीलयन्, सपदि immediately, nayane मीलयन्, he closes both the eyes as if he will ward the sight of his mother approaching. तादृश मिथ्या गोपः विश्वगोप्ता पायात्। तादृशः मिथ्या, केवलं गोपवेषधारी जगद्रक्षकः कृष्णः इति अत्र कुत्रापि नास्ति। मिथ्या गोपः एव कृष्णस्य विशेषणम् अस्य। तादृशः विश्वरक्षकः कृष्णः मां रक्षतु इति अत्र प्रार्थना अस्ति। यदा एतं श्लोकं यदा वदन्ति, एतत् पद्यं, भवताम् अक्ष्णोः पुरतः नवनीतचोरस्य चित्रणम् आगच्छति। अन्तिममेकं श्लोकं वक्तुम् इच्छामि। एतत् पादुकासहस्रस्य सुभाषितपद्धतिः अस्ति। तत्र इट्स् द 8,620 श्लोकः पद्यम्। एतत्तु इदानीन्तन परिस्थितिः यथा अस्ति, कोरोना, तत् सर्वं केनापि न ऊहापि न कृतम्, एवं भवति परिस्थितिः भविष्यति इति। सर्वे बहु अग्रिमवर्षे तत् करोमि, एवं करोमि इति वयं सर्वे भविष्यत् विषये बहु चिन्तयामः। तद् केवलम् इदानीम् अस्माकं सामान्यानां विषये वा न, पूर्वं त्रेतायुगे एव तद् आसीत्। अस्तु, पश्यामः। रामे राज्यं पितुरभिमतं सम्मतं च प्रजानां, माता वव्रे तदपि भरते सत्यवादी ददौ च। चिन्तातीतः समजनि तदा पादुकाग्र्याभिषेकः, दुर्विज्ञानस्वहृदयमहो दैवमत्र प्रमाणम्। आचार्याः वदन्ति पादुकायाः कीदृशः प्रभावः। had anybody expected? तत्र the padukas ruled Ayodhya for 14 years, and each shloka there, when Deshika is describing the padukas, it says the paduka rajyam, it was better than being ruled by a king. They say nothing, no complaint, no crimes, nothing when that paduka devi tatra rajya abhishekta asit iti bahu vidhaihi to describe padukas in 1,000 ways. Just imagine what might be the imagination of Acharya. So here it's about when रामस्य यौवराज्याभिषेक सन्दर्भः। तदा किम् आसीत्?
पितुः अभिमतं रामे राज्यम् इति। दशरथ किम् इच्छति? ज्येष्ठपुत्रस्य रामस्य यौवराज्याभिषेकः इति सः इच्छति। प्रजानां च सम्मतम्। अयोध्या प्रजाः अपि अस्माकं राजा अस्माकं रामः लोकाभिरामः अभिरामः सः युवराजः भविष्यति इति तेषामपि सम्मतं, तेषां सम्पूर्णसम्मतिः अस्ति। ते अपि अस्तु श्वः अभिषेकः राज्याभिषेकः भविष्यति, वयं सर्वे तम् अभिषेक महोत्सवं द्रक्ष्यामः इति तेषामपि। अनन्तरं माता वव्रे तदपि भरते। माता इत्युक्ते कैकेयी, तत् इत्युक्ते तद् पदं यौवराज्यपदं भरते वव्रे स्वस्याः पुत्रस्य भरतस्य भरताय वव्रे वव्रे इत्युक्ते सा वरयामास। she asked, she wanted that post for Bharata. Satyavadi dadaucha. As Dasharatha had given word, saha satyavakyat na vichalami iti tasya evam pratigya asit, ataha saha dadau tad rajyam tat padam यौवराज्य पदं भरताय ददौ। किन्तु भरतः राजा अभवत् वा? न। चिन्तातीतः समजनि तदा चिन्तातीतः समजनि इत्युक्ते जातः। किं जातं? पादुकाग्र्याभिषेकः जातः। कस्यापि एतद् एवं भविष्यति इति किञ्चित् वा मनसि आसीत् वा? न। पादुकायाः अभिषेकः, पादुकाग्र्याभिषेकः जातः। एवं दुर्विज्ञानस्वहृदयमहो, अस्माकं हृदयस्य आशयः कः? तत्सर्वं तथ्यं भविष्यति वा इति कोऽपि न जानाति। दैवम् अत्र प्रमाणं। दैवम् इत्युक्ते फेट्, प्राविडेन्स्, द डेस्टिनी डिसैड्स् एव्रिथिङ्ग् इति अत्र पादुकायाः विषये आचार्याः वदन्ति। अत्र अद्य केवलं वेदान्तदेशिकानां कविता कौशलविषये अहं वक्तुम् इच्छामि स्म। यतः बहवः पण्डिताः वैशिष्टाद्वैतसिद्धान्ते तस्य रामानुजाचार्येण यत् दर्शनविषये उक्तं तत्सर्वं बहवः, अहं तु तत्सर्वं तत् वक्तुम् अहं तु असमर्था अस्मि। किन्तु स्तोत्रेषु यद्यपि एतत् देवता विषयकस्तोत्राणि, तन्मध्ये कथं काव्यसौन्दर्यम् आस्वादयितुं शक्यते इति अत्र एतत् वक्तुम् इच्छामि स्म। अनन्तरम् अस्माकं गद्यकाव्यस्य आरम्भः भविष्यति। अग्रिम अवधेः आरभ्य तत् साक्षात् तदेव भविष्यति। केवलम् एतत् स्थालीपुलाकन्यायेन इति उक्तवती। जस्ट् अ सैम्पल आफ् वेदान्त देशिकास् वर्क्स्. He is a logician, mathematician, everything. He has built a well, he has sculpted his own image, which they say even today it's worshipped in Tiruvahindrapura. And the well that he dug is still there. Aham na drishtavati, kintu bahutra patitavati. Evam ekaika shastram na sarvatantra swatantraha iti प्रशस्तेः सम्पूर्णतया सार्थक्यम् आचार्यैः प्राप्तं। तादृश आचार्यस्य एका कृतिः रघुवीरगद्यं, तत् साक्षात् किमिति पश्यामः। क्षम्यतां, समयः किञ्चित् अत्र द्रष्टुम् इच्छामि। किं क्वश्चन् आन्सर्स्? क्षम्यताम्, अद्य अहं किं कर्तुं शक्नोमि? ललितासहस्रनाम्नः कक्षा अस्ति इति तत् कृपया तान् एव पृच्छन्तु। Many have expressed the same this thing. 2 classes are there in the same time iti. What you have to do is tatra ekah upayah asti. एकं तु अग्रिमदिने शृण्वन्तु। तथा केवलं तत्र उपायः तावदेव। यद् भवताम् अधिक प्राशस्त्यमस्ति तत् साक्षात् शृणोतु। अन्यम् अग्रिमदिने एनीवे that will be uploaded. You can enjoy that. भवतां इच्छा।
अनन्तरम् अन्यदेकं वक्तुम् इच्छामि स्म। सामान्यतया यदा वेदान्तदेशिकानां स्तोत्रपठनं भवति, केवलं वेदान्तदेशिकानाम् इति न, यदा इदानीं विष्णुसहस्रनाम्नः अथवा यद् तादृश श्लोकानां पठनात् पूर्वं ऋषि छन्दो देवता इति तत् सः क्रमः वयं पालयामः। अत्रापि आरम्भे अन्ते देशिकानां स्मरणं कृत्वा, यतः ईदृशं महत् कार्यं तैः कृतं, तेषां स्मरणं विना अस्माकं किमपि न सिद्ध्यति इति धिया सः एकः क्रमः आरम्भे अपि भवति, अन्ते अपि भवति, तद् वयं कुर्मः। Question and answers I'll try to from next class. अहम् एवं चिन्तयामि, तत् पुनरेकवारं तद् सोमवासरे वदामि। आफ्टर् ईच क्लास अहं किञ्चित् इंटराक्शन इच्छामि। अतः यदा अहं गद्यम् आरम्भं करोमि, प्रथम कक्षायां तु किमपि न भवति, द्वितीयकक्षायां प्रथमकक्षायां यत् पाठितं तस्य द्वयोः अवकाशं दातुम् इच्छामि। One can recite the churnikas, the other can explain again whatever I have explained in the previous class, without taking much time. Let it not be too elaborate. तादृशं कर्तुम् इच्छामि, तद् वदामि सोमवासरे, तत् कथम् इति वदामि। पूर्वमेव तद् कुर्मः तथा। अस्तु, अद्य स्थगयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादाः। शुभरात्रिः। संस्कृतम् अतीव सरलं, सुलभं, सुन्दरं। कोऽपि पृष्टवान् अस्ति सर्वं संस्कृतेन एव भवति वा इति। 90%. Of course, for each churnika I will try to give a very simple English meaning. आंग्ल भाषायाः तत्र काठिन्यं किम् इत्युक्ते, for such vast descriptions, it's very, even in English it will be very difficult. So I'll try to simplify it according to my knowledge, of course. For each line I will give one Samskrita sarala bhavartah, anantaram Angla bhashaya bhavartah. प्रतिपदार्थं तु संस्कृतभाषया एव वदामि। संस्कृतम् अतीव सुलभं. You will experience this for each, and you will be learning one more samanarthaka pada also. Your knowledge also and your vocabulary also improves. अतः पुनः प्रार्थयामि, संस्कृतं कष्टं नास्ति, अतीव सुलभं, सुन्दरं, सरलम् अस्ति। अतः अधिकं संस्कृतभाषया एव वदामि। भवन्तः अवधानेन शृण्वन्तु। मध्ये मध्ये यत्र आवश्यकं किञ्चित् आङ्ग्लभाषया अपि वदामि। एकघण्टां यावत् संस्कृतम् एव शृण्वन्तु। अनन्तरं वयं संस्कृतभवनं रचयामः। अस्माकं लक्ष्यं तत्र अस्ति। We have to bring back that glory of India. अतः तद् भवतां सहकारं पुनः पुनः प्रार्थये। धन्यवादाः। शुभरात्रिः।